शनि शनिस्त्र दशरथ उवाच प्रसन्नो यदि मे सौरे एक वर पर रोहिणी भेदय्वा तो न गव्य कदाचन सरिता सागरा यद्राक मेदिनी याचित महासौरे नन्यमिच्छाम्यहम् एवमस्तु शनि प्रोक्तं वरलब्धातु शाश्वतं प्राप्येव तु वरं राजा कृतकृत्यो भवत्सदा पुनरेवाब्रवीतुष्टो वरं वरं सुव्रत नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभया कृते नमः पुष्कलगात्राय स्थूलरोम्णे त वै नमः नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तुते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करेभयदाय च अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेऽस्तु कश्च तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगः या विलोकिता सर्वे समूल प्रसाद कुरु मे सौरे स्तुतस्तदा सौरी ग्रहराजो महाबलः दशरथ उवाच प्रसन्नो यदि मे सौरे वरं देही ममेत्स्मितम् अद्य प्रभृतिपिङ्गाक्ष पीडादेया न कस्यचिचित् श्रीदशरथकृतशनिस्तोत्र सम्पूर्णं श्रीशनेश्वराय नमः